कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति। जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं षष्ठस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच निवृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यदसंसृतिः। निवृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यदसंसृतिः। प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुनेः योऽसाबलीन प्रकृतेर्गुणसर्गः पुनः पुनः। अधर्मलक्षणा नानानरकाश्चानुवर्णिताः मन्वन्तरश्च व्याख्यात आद्यस्वायम्भुवो यतः। प्रियव्रतोत्तानपदोर्वंशस्तच्चरितानि च द्वीपवर्षसमुद्राद्रिनद्युद्यानवनस्पतीन् धरामण्डलसंस्थानं भागलक्षणमानतः। ज्योतिषां विवराणां च यथेदमसृजद विभुः। अधुनेह महाभाग यथैव नरकान्नरः नानोग्रयातनान्नेयात् तन्मे व्याख्यातुमर्हसि। श्रीशुक उवाच न चेदिहैव पचितिं यथांहसः कृतस्य कुर्यान्मन उक्तिपाणिभिः। ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्तिग्मयातनाः। तस्मात् पुरैवास्विह पापनिष्कृतौ यतेतमृत्योरविपद्यतात्मना। दोषस्य दृष्ट्वा गुरुलाघवं यथाभिषक्चिकित्सेतरुजां निदानवेत्। राजोवाच दृष्टश्रुताभ्यां यत् पापं जानन्नप्यात्मनो हितं करोति भूयो विवशः प्रायश्चित्तमथो कथम्। क्वचिन्निवर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमतो पार्थं मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच कर्मणा कर्मनिर्हारो न ह्यात्यन्तिक इष्यते अविद्वद् अधिकारित्वात् प्रायश्चित्तं विमर्शनम्। नास्नतः पथ्यमेवान्नं व्याधयोऽभिभवन्ति हि एवं नियमकृतराजन् शनैः क्षेमाय कल्पते। तपसा ब्रह्मचर्येण समेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाग्बुद्धिजं धीरा धर्मज्ञाः श्रद्धयान्विताः क्षिपन्त्यगं महदपि वेणुगुल्ममिवानलः। केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुन्वन्ति कार्त्स्नेन निहारमिव भास्करः। न तथा ह्यगवान् राजन् पूयेत तपादिभिः यथा कृष्णार्पितप्राणस्तत्पुरुषनिषेवया। सध्रीचीनो ह्ययं लोके पन्थाः क्षेमो कुतो भयः। सुशीलाः साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि चीर्णानि नारायणपराङ्मुखम्। न निष्पुनन्ति राजेन्द्र सुराकुम्भमिवापगाः। सकृन्मनः कृष्णपदारविन्दयोर्निवेशितं तद्गुणरागियैरिह
न तेयमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि जीर्णनिष्कृताः। अत्र चोदाहरन्तीमम् इतिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्तं निबोध मे। कान्यकुब्जे द्विजः कश्चित् दासीपतिरजामिलः नाम्ना नष्टसदाचारो दास्याः संसर्गदूषितः। वन्द्यक्षकैतवैश्चोर्यैर्गर्हितां वृत्तिमास्थितः बिभ्रत्कुटुम्बमसुचिर्यातयामास देहिनः। एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन् 88 समाः। तस्य प्रवयसः पुत्रा 10 तेषां तु योबमः। बालो नारायणो नाम्ना पित्रोश्च दयितो भृशम् सबद्धहृदयस्तस्मिन् अर्भके कलभाषिणी। निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशम् भुञ्जानः प्रपिबन् खादन् बालकस्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकम्। स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मतिं चकारतनये बाले नारायणाह्वये। सपासहस्तां स्त्रीन् दृष्ट्वा पुरुषान् वृषदारुणान् वक्रतुण्डानूर्ध्वरोम्ण आत्मानं नेतुमागतान्। दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयम् प्लावितेन स्वरेणोच्चैराजुहावाकुलेन्द्रियः। निशम्य म्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तुर्नाम महाराज पार्षदाः सहसा पतन्। विकर्षतोऽन्तर्हृदयात् दासीपतिमजामिलं यमप्रेष्यान् विष्णुदूता वारयामासुरोजसा। ऊचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः केयूयं प्रतिषेद्धारो धर्मराजस्य शासनम्। कस्य वा कुत आयाताः कस्मादस्य निषेधथ। किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः। सर्वे पद्मपलासाक्ष्याः पीतकौसेयवाससः किरीटिनः कुण्डलिनो लसत्पुष्करमालिनः। सर्वे च नूत्नवयसः सर्वे चारुचतुर्भुजाः धनुर्निसङ्गासि गदा शङ्खचक्राम्बुजश्रियः। दिशो वितिमिरालोकाः कुर्वन्तः स्वेन रोचिषा। किमर्थं धर्मपालस्य किङ्करान्नो निषेधथ। श्रीशुक उवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्यूचुः प्रहस्येदं मेघनिर्ह्रादया गिरा। विष्णुदूत ऊचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूत धर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं। कथं स्विद् ध्रियते दण्डः किं वास्य स्थानमीप्सितं। दण्ड्याः किं कारिणः सर्वे आहोस्वित् कतिचिन्नृणाम्। यमदूत ऊचुः वेदप्रणिहितो धर्मो ह्यधर्मस्तद्विपर्ययः। वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुमा। येन स्वधाम्न्यमीभावा रजः सत्त्वतमोमयाः गुणनामक्रियारूपैर्विभाव्यन्ते यथा तथम्। सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याहनिदिशः। कं कुः कालो धर्म इति हेते दैह्यस्य साक्षिणः।
एतैरधर्मो विज्ञातस्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानघाः कारिणां गुणसङ्गोऽस्ति देहवान्न ह्यकर्मकृत् येन यावान् यथा धर्मो वेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वै यथेह देवप्रवरास्त्रैविध्यम् उपलभ्यते भूतेषु गुणवैचित्र्यात् तथान्यत्रानुमीयते वर्तमानोऽन्ययोः कालो गुणाभिज्ञापको यथा एवं जन्मान्ययोरेतद्धर्माधर्मनिदर्शनम् मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवान् अजः यथाज्ञस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वमपरं नष्टजन्मस्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशोऽश्नुते तदेतत् षोडशकलं लिङ्गं शक्तित्रयं महत् धत्तेनु संसृतिं पुंसि हर्षशोकभयार्दिताम् देह्यज्ञोजितषड्वर्गो नेच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यते न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत् कार्यते ह्यवशः कर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत् स एव न चिरात् ईशसङ्गाद् विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मृदुरदान्तः सत्यवान् मन्त्रविच्छुचिः गुरुवग्न्यतिथिवृद्धानां शुश्रूषुरनिरहङ्कृतः सर्वभूतसुहृत्साधुर्मितवाग् अनसूयकः एकदासौ वनं यातः पितृसन्देशकृद्विजः आदाय ततावृत्तः फलपुष्पसमितकुशान् ददर्शकामिनं कञ्चित् शूद्रं सह भुजिष्यया पीत्वा च मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विश्लथन्नीव्या व्यपेतं निरपत्रपं क्रीडन्तम् अनुगायन्तं हसन्तम् अनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगामरिच्छयवशं सहसैव विमोहितः स्तम्भयन्नात्मनात्मानं यावत् सत्त्वं यथा श्रुतं न सशाकसमाधातुं मनोमदनवेपितं तन्निमित्तस्मरव्याजग्रहग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्माद् विररामः तामेव तोषयामास पितॄणार्थेन यावता ग्राम्यैर्मनोरमैः कामैः प्रसीदेत यथा तथा विप्रां स्वभार्यामप्रौढां कुले महति लम्बितां विससर्जाचिरात् पापः स्वैरिण्यापाङ्गविद्धधीः यतस्ततश्चोपनिन्ये न्यायतो धनं बभारास्याः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यदसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगर्हितः
अवर्तत चिरं कालम् अघायुरसुचिरमलात् तत एनं दण्डपाणे सकाशं कृतकिल्बिषं नेष्यामो कृतनिर्वेशं यत्र दण्डेन शुध्यति। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने प्रथमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्रीमन्नारायण। कृष्ण गोविंद हरे मुरारी हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति गोविंद दामोदर माधवेति गोविंद